नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्म। अद्य वयं मेघदूतस्य तृतीय भागस्य विषये आलोचनां कुर्मः। तस्य स्थित्वा कथमपि पुरः कौतुकाधान हेतो रन्तर्बाष्पश्चिरमनुचरो राजराजस्य दध्यौ मेघालोके भवति सुखिनोऽन्यथा वृत्तिचेताः कंठाश्लेष प्रणयिनि जने किं पुनर्दूरसंस्थे। नंबर 1, कौतुक शब्दस्यार्थः कः? अभिलाषः। आधान शब्दस्यार्थः कः? उत्पत्तिः। अंतर्बाष्प इत्युक्ते किं? निरुद्धाश्रुः। कस्मात् कारणात् अंतर्बाष्प इति शब्दाः? कालिदासः अवोचत्। धीरोदात्त नायकत्वात्। चिरम् इत्यस्यार्थः कः? बहुकालपर्यन्तम्। अनुचर शब्दस्य अर्थः कः? भृत्याः। अस्मिन् तृतीये श्लोके अनुचराः कः भवति? यक्ष्याः। राजराजाः कः? कुबेराः। अस्मात् राजराजधनाधिपः इति अमरकोशे अयं विषयः उक्तः अस्ति। दध्यौ कस्मिन् लकारे भवति? लिट् लकारे भवति। दध्यौ इत्यत्र धातुः कः? धै चिन्तायाम् इति धातुः। मेघालोके अत्र आलोक शब्दस्यार्थः कः? दर्शनम्। यक्ष्याः कीदृशाः नायकाः भवति? धीरोदात्तनायकाः। सुखिनः इत्युक्ते किं? सुखयुक्तस्य। अन्यथा वृत्तिः का? विकारं प्राप्नोति। कंठाश्लेषाः इत्यत्र आश्लेष शब्दस्यार्थः कः? आलिंगनम्। प्रणयिनि जने इत्युक्ते किं? प्रियरूप जने। प्रियरूपे जने वा। दूरसंस्थे इत्युक्ते किं? विप्रकृष्ट युक्ते। वियोगिनां मेघदर्शनेन किं भवति? अभीष्टजनस्य स्मरणं जायते। मेघाः कीदृशाः विभावाः भवति? उद्दीपन विभावाः। प्रियायाः उद्दीपकाः कः भवति? मेघाः। अनुचराः अत्र प्रत्ययः कः? टप् प्रत्ययः। अनुचराः अत्र केन सूत्रेण टप् प्रत्ययो भवति? चरेष्ट इत्यनेन सूत्रेण। अंतर्बाष्प विग्रहवाक्यं कथं भवति? अंतर्गतः वाष्पः यस्य सः। अंतर्वाष्प
इत्यत्र समासः कः? बहुव्रीहि समासाः। कौतुकम् इत्यस्य विग्रहवाक्यं कथं भवति? कुतूकम् एव कौतुकम्। कौतुकम् इत्यत्र प्रत्ययः कः? अण् प्रत्ययः। कौतुकम् इत्यत्र केन सूत्रेण अण् प्रत्ययो भवति? प्रज्ञादिभ्यो अण् इत्यनेन सूत्रेण। कौतुकाधानम् अत्र विग्रहवाक्यं कथं भवति? कौतुकस्य आधानम्। कौतुकाधानम् इत्यत्र समासः कः? षष्ठी तत्पुरुष समासाः। आधानम् अत्र प्रत्ययः कः? ल्युट् प्रत्ययः। पुरः इत्यत्र प्रत्ययः कः? असि प्रत्ययः। पुरः इत्यत्र केन सूत्रेण असि प्रत्ययो भवति? पूर्वाधरावताराणामसि पुरधवस्यैषाम् इत्यनेन सूत्रेण अशि प्रत्ययः भवति। आलोकः अत्र प्रत्ययः कः? घञ् प्रत्ययः। सुखिनः इत्यत्र कः प्रत्ययः भवति? इनि प्रत्ययः। सुखिनः इत्यत्र केन सूत्रेण इनि प्रत्ययः भवति? अत इनि ठनौ इति सूत्रेण। कंठाश्लेष प्रणयिनिजने कस्य विशेषणं भवति? यक्षस्य। दूरसंस्थे अत्र कः समासः भवति? सप्तमी विशेषण बहुव्रीहि समासः भवति। दूरसंस्थे केन सूत्रेण अडागमः भवति? आतश्चोपसर्गे इत्यनेन सूत्रेण अडागमः भवति। तस्य स्थित्वा इत्यस्मिन् श्लोके कः न्यायः विद्यते? कौमुतिकन्यायः विद्यते। कंठाश्लेष प्रणयिनिजने इत्यत्र कः अलङ्कारः भवति? अर्थान्तरन्यासालङ्कारः भवति। कंठाश्लेष इत्यत्र किं छन्दः भवति? मन्दाक्रान्ता छन्दः भवति। राजराजस्य अत्र समासः कः? षष्ठी तत्पुरुष समासः। राजराजस्य विग्रहवाक्यं कथं भवति? राज्ञां राजा राजराजः तस्य राजराजस्य। राजराजः अत्र केन सूत्रेण टच् प्रत्ययः भवति? राजाः सखिभ्यश्टच् इत्यनेन सूत्रेण टच् प्रत्ययः भवति। राजराजः इत्यत्र प्रथमे राजशब्दस्यार्थः कः? यक्ष्यः। कस्य कोशस्यानुसारेण राजराजः इत्यत्र
प्रथम राज शब्दस्यार्थः यख्यः भवति विश्वकोशानुसारेण यथा राजा प्रभो नृपे चंद्रे क्षत्रिय शक्रयोः अनुचराः इत्यत्र धातु प्रत्ययो गौ भवतः चरगति भक्षणयोः इति धातुः ट प्रत्ययः च भवतः अनुचराः इत्यत्र केन सूत्रेण ट प्रत्ययः भवति चरेष्ट इत्यनेन सूत्रेण स्थित्वा इत्यत्र कः प्रत्ययः भवति त्वा प्रत्ययः सुखी इत्यस्य विग्रहवाक्यं कथं भवति सुखम अस्य अस्तीति अन्यथा वृत्तिः विग्रहवाक्यं कथं भवति अन्यथा वृत्तिः यस्य तत् अन्यथा वृत्तिः विग्रहवाक्यं कथं भवति अन्यथा वृत्तिः यस्य तत् अन्यथा वृत्तिः अत्र समासः कः बहुव्रीहि समासः मेघालोके अत्र केन सूत्रेण सप्तमी विभक्तिः कृता अस्ति यस्य च भावेन भावलक्षणम् इत्यनेन सूत्रेण सप्तमी विभक्तिः कृता अस्ति संस्थानम् इत्यत्र प्रत्ययः कः आं प्रत्ययः संस्थानम् इत्यत्र केन सूत्रेण आं प्रत्ययो भवति आतश्चोपसर्गे इत्यनेन सूत्रेण आं प्रत्ययः भवति दूरसंस्थे इत्यत्र विग्रहवाक्यं कथं भवति दूरे संस्था यस्य सः दूरसंस्थ इत्यत्र कः समासः बहुव्रीहि समासः दूरसंस्थे इत्यत्र केन सूत्रेण ज्ञापित व्याधिकरण बहुव्रीहि समासः भवति सप्तमी विशेषणे बहुव्रीहौ इत्यनेन सूत्रेण किं पुनः दूरसंस्थे इत्यत्र कः अलङ्कारः भवति अर्थापत्यालङ्कारः भवति किं पुनः दूरसंस्थे इत्यत्र अर्थापत्यालङ्कारः केन न्यायेन भवति कौमुदिकन्यायेन अर्थान्तरन्यासार्थापत्योः अलङ्कारयोः द्वयोः मेलनेन कः अलङ्कारः भवति संसृष्ट्यलङ्कारः भवति संसृष्ट्यलङ्कारस्य लक्षणं किम् मिथोनपेक्षयैतेषां स्थितिः संसृष्टिरुच्यते अद्य एतावत् पर्यन्तं वयं मेघदूतस्य तृतीय भागस्य इत्युक्ते तृतीय श्लोकस्य विषये आलोचनां कृतवन्तः श्वः चतुर्थ श्लोकस्य चतुर्थ भागस्य विषये आलोचनां वयं करिष्यामः अस्मात् सर्वेभ्यः धन्यवादाः।
नमो नमः।